श्रीपराङ्कुश अष्टकम्। त्रैविद्यवृद्धजनमूर्धविभूषणं यत् सम्पच्च सात्विकजनस्य यदेव नित्यं यद्वा शरण्यमशरण्यजनस्य पुण्यं तत्संश्रयमेव वकुलाभरणाङ्घ्रियुग्मं भक्तिप्रभावभवदद्भुतभावबन्ध सन्दुक्षितप्रणयसार रसौघपूर्णः वेदार्थरत्ननिधिरच्युत दिव्यधाम जीत्यापराङ्कुशपयोधिरसीमभूमा ऋषिं जुचामहे कृष्ण तृष्णातत्त्वमिवोदितं सहस्रशाखां योद्राक्षी द्राविडं ब्रह्मसंहितां यज्ञो सहस्रमपहन्ति तमांसि पुंसां नारायणो वसति यत्र सशङ्खचक्रः यन्मण्डलं श्रुतिगतं प्रणमन्ति विप्राः तस्मै नमो वकलभूषणभास्कराय। प्रत्युः प्रसादेन प्राप्तसार्वज्ञसम्पदं प्रपन्नजनकूटस्थं प्रपद्ये श्रीपराङ्कुशं षट्कोपमुनिं वन्दे षटानां बुद्धिः दूषकम् अज्ञानं ज्ञानजनकं त्रीणीमूलसंश्रयं वकुलाभरणं वन्दे जगदाभरणं मुनिं यश्रुतेरुत्तरं भागं चक्रे द्राविडभाषया नमज्जनस्य चित्तभित्तिभक्तिचित्रतूलिका भवाहि वीर्यभञ्जने नरेन्द्रमन्त्रयन्त्रणा प्रपन्नलोककैरवप्रसन्नचारुचन्द्रिका षटारिहस्तमुद्रिका हठाद्बुनोतु मे तमः। वकुलाङ्कृतं श्रीमच्चटकोपपदद्वयम् अस्मात्कुलधनं भोग्यमस्तु मे मूर्तिभूषणम् इति श्रीपराशरभट्टराचार्यकृतश्रीपराङ्कुशाष्टकम्।